द्वितीयस्कन्धः अथैकत्रिंशोऽध्यायः 31st chapter from श्लोका 1. श्रीभगवानुवाच कर्मणादैव नेत्रेण जन्तुर्देहोपपत्तये प्रिया प्रविष्ट उदरम् कुंसो रेतः कनाश्रयः कललं तु एकरात्रेण पञ्चरात्रेण बुद्बुदम् दशाहेन तु कर्कन्दुः ये षण्डं वा ततः परम् मासेन तु शिरोद्वाभ्याम् बाह्वङ्ग्रयादि अङ्गविग्रहः न खलो मास्ति शर्माणि लिङ्गच्छिद्रोद्भवस्त्रिभिः चतुर्भिः दातवः सप्त पञ्चभिः क्षुद्रद् उद्भवः षड्भिर्जरायुनावीतः इक्षो भ्राम्यति दक्षिणे मातुर्जग्धान्नपानाद्यैः एधद्धातुरसंवते श्वेते विन्मूत्रयोर्गर्ते जन्तुः जन्तु संभवे
तितिक्षत सर्वाङ्गः सौकुमार्यात् प्रतिक्षणम् मूर्छाम् आप्नोत्युरुक्लेशः तत्रत्येक्षुधितैर्मुहुः तटु तीक्ष्णोष्णलवण रूक्षाम्लादिभिरुल्बणैः मातृभुक्तैरुपस्पृष्टः सर्वाङ्गोत्थितवेदनः कुल्बेन संवृतस्तस्मिन् च बहिरावृतः आस्ते कृत्वा शिरः कुक्षौ शुद्धपृष्ठशिरोधरः अकल्पः स्वाङ्गचेष्टायाम् शकुन्त इव पञ्जरे तत्र लब्धस्मृतिर्दैवात् कर्मजन्म शतोद्भवम् स्मरन् दीर्घमनुच्छ्वासम् शर्म किं नाम विन्दते आरभ्य सप्तमान् मासात् लब्धबोधोऽपि वेपितः नैकत्रास्ते सूतिवातैः इष्टा भूरिव सोदरः
सप्तवद्रिः कृताञ्जलिः विन्ततं विप्लवयाम् वाचा येनोदरेऽर्पितः जन्तुरुवाच तस्योपसन्नमवितुं जगदिच्छयात् यानातनोर्भुवि चलच्चरणारविन्दम् सोऽहं व्रजामि शरणं हि अकुतो भयं मे येनेदृशी गतिरदर्श्य ततोऽनुरूपा यत्वत्र बद्ध इव कर्मभिरावृतात्मा भूतेन्द्रियाशयमहीमवलम्ब्य मायाम् आस्ते विशुद्धमविकारमखण्डबोधम् आतप्यमान हृदये वसितं नमामि यः पञ्चभूतरचिते रहितः शरीरे खण्डो यतेन्द्रियगुणार्थचिदात्मकोऽहम् विकुण्ठमहिमानं ऋषिन्तमेनम् वन्दे परं प्रकृतिपूरुषयोः पुमांसम् यन्मायया
कर्म निबन्धनेऽस्मिन् सांसारिके पतिचरन्तनभिश्रमेण नष्टस्मृतिः पुनरयं प्रवृणीत लोकम् नित्याकया महदनुग्रहमन्तरेण ज्ञानं यदेतददधात् कथमः स देवः त्रैकालिकं स्थिरचरेष्वनुवर्तितांशः संजीव कर्म पदवीम् अनुवर्तमानाः तापत्रयोपशमनाय वयं भजेम देहन्यदेह विवरे जठराग्निनासृक् हिन्मूत्रकूपपतितो वृषतप्तदेहः इच्छन्नितो विवसितुं गणयन् स्वमासान् निर्वास्यते कृपणधीर्भगवन् कदा दृशीं गतिमसौ दशमास्य ईश संग्राहितः पुरुदयेन भवादृशेन तेनैव तुष्यतु कृतेन स दीननाथः को नाम तत्प्रतिविनाञ्जलिमस्य कुर्यात्
पश्यत्ययं दिशनयाननु सप्तवद्भिः शारीरके दमशरीर्यपरस्वदेहे शारीरके दमशरीर्यपरस्वदेहे यत्सृष्टया तमहं पुरुषं पुराणम् पश्ये बहिर्हृदि च चैत्यमिव प्रतीतम् सोऽहं वसन्नपि विभो बहु दुःखवासम् गर्भाण्ड निर्जिगमिषे बहिरन्धकूपे यत्रोपयातमुपसर्पति देवमाया नित्यामतिर्यदनु संस्कृति चक्रमेतत् तस्मादहं विगत विक्रम उद्धरिष्य आत्मानमाशुतमस सुहृदात्मनैव भूयो यथा व्यसनमेतदनेकरन्ध्रम् पामे भविष्यदुपसादित विष्णुपादः